अर्धदेहं गिरौ संस्थितं सर्पहारं सुरेशं परब्रह्म ब्रह्मादिभिर्वन्द्यमानो शिवं शङ्करं शम्भुमीशानमीडे कपालं त्रिशूलं कराभ्यां ददानं पदाम्बोजनं राजकाममुददानं बलिवर्धयानां सुराणां प्रधानं शिवं शङ्करं शम्भुमीशानमीडे शरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं धनेशस्य मित्रम् अपर्णाकळत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमीशानमीडे हारं सर्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारं श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शम्भुमीशानमीडे स्तवं यः प्रभाते नरः शूलपाणे पठेत् सर्वदा वर्गसेवानुरक्तः सुपुत्रं धनं धान्यमित्रे कळत्रं विचित्रं समाराध्य मोक्षं प्रयाति इति श्रीशिवाष्टकं हरिः ओम्।